ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम भौमिर्भौम न। ओम भौमिर्भौम न। ओम भौमिर्भौम न। द्यौर्वरिणान्तरिक्षं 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 महित्वा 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 उपस्थेते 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 देव्यदितेऽग्निं देव्यदितेऽग्निं देव्यदितेऽग्निम् अन्नादम् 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 अन्नाद्यायादधे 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 आयङ्गौः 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 प्रश्निरक्रं प्रश्निरक्रं प्रश्निरक्रम् ईददनन् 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 मातरम्बुरः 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 पितरञ्च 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 प्रयं सुवः प्रयं सुवः प्रयं सुवः वंशद्धाम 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 विराजति वाक्पतङ्गाय शिश्रिये विराजति वाक्पतङ्गाय शिश्रिये विराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः प्रत्यस्य वहद्युभिः प्रत्यस्य वहद्युभिः अस्य प्राणादपान् अस्य प्राणादपान् अस्य प्राणादपान् अत्यन्तश्चरति रोचना अत्यन्तश्चरति रोचना अत्यन्तश्चरति रोचना व्यख्यन् महिषस्सुवः व्यख्यन् महिषस्सुवः व्यख्यन् महिषस्सुवः यत्वा आक्रुद्धः यत्वा आक्रुद्धः यत्वा आक्रुद्धः परोवपमन्युना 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 यदवर्त्या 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 सुकल्पमग्ने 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 तत्तवपुनस्त्वोद्दीपयामसि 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 यत् मन्युपरोक्तस्य यत् मन्युपरोक्तस्य यत् मन्युपरोक्तस्य पृथिवीमनुदध्वसे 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 आदित्या विश्वे आदित्या विश्वे आदित्या विश्वे तद्देवावसवश्च समाभरन् तद्देवावसवश्च समाभरन् तद्देवावसवश्च समाभरन्